परिभाषेन्दुशेखरः नत्वा साम्बं शिवं ब्रह्मनागेशः कुरुते सुधीः बालानां सुखबोधाय परिभाषेन्दुशेखरम्। इदानीं तृतीया परिभाषा समाप्ता किल। तदनन्तरम् अनेकान्ताः अनुबन्धाः तद्विषये वक्तव्यम्। इत्संज्ञकाः अनुबन्धाः तदानीमेव पूर्वमुक्तम्। येषां वर्णानाम् इत् इति संज्ञा भवति ते वर्णाः अनुबन्धाः। तेषु अवयव अनवयवत्वसन्देहः। अनुबन्धः यः प्रधानः विद्यते तस्य अनुबन्धः किम् अवयवः अथवा न अवयवः इति संशयः। इतः पूर्वमेव उक्तं मया ङि ओसु सुप् इति वदामः। सुप् प्रत्ययः उपदेशकाले सुप् इति पकारोपि निर्दिष्टः उपदिष्टः। पकारस्य हलन्त्यं सूत्रेण इत्संज्ञा भवति। एवञ्च पकारः अनुबन्धः। सुप् इति व्याकरणशास्त्रे पकारः श्रूयते। अतः कश्चन वैयाकरणः किं चिन्तयति, सुप् इति प्रत्यये सप्तमी बहुवचनप्रत्यये पकारः अवयवः इति चिन्तयति। परन्तु लोकव्यवहारे रामे रामयोः रामेषु कृष्णेषु इति सर्वत्र पकारः न श्रूयते। एवञ्च पकारः न अवयवः इति कश्चन चिन्तयति। अतः कदाचित् अस्माकम् अनुभवः एवमस्ति, कदाचित् अनुभवः तथा अस्ति। अतः संशयः किम् अवयवः उत अनवयवः इति संशयः। अत आह एतादृश संशयनिवृत्तये आह वदति अनेकान्ताः अनुबन्धाः इति। एकान्ताः नाम अवयवाः। एकान्ताः नाम अवयवाः। न एकान्ताः अनेकान्ताः। न एकान्ताः अनेकान्ताः। अनुबन्धाः न अवयवाः। अनुबन्धाः न अवयवाः। अनेकान्ताः अनवयवाः इत्यर्थः। तत्र अनुबन्धाः अवयवाः न। किं कारणम् इत्युक्ते सः वदति, यदि पश्यतु लोके एवं व्याप्तिः विद्यते। यः यस्य अवयवः सः सदा तेन सह उपलभ्येत। हस्तः मनुष्यस्य अवयवः। यत्र यत्र मनुष्यः दृश्यते तत्र सर्वत्र हस्तः अपि दृश्यते। यत्र यत्र मनुष्यः गच्छति तत्र सर्वत्र हस्तोपि गच्छति। एवं च अवयवस्य इदं लक्षणमस्ति, अवयविना सह सदा उपलब्धिः इति। उपलब्धिः नाम प्राप्तिः इति। अनवयवः कथमस्ति इत्युक्ते कदाचित् प्राप्यते कदाचित् न प्राप्यते। कञ्चुकमस्ति। कञ्चुकं नाम किं? कश्चन चिन्तयति, बालकः चिन्तयति, यथा वा हस्तः अस्माकम् अवयवः अस्ति एवं कञ्चुकमपि किम् अस्माकम् अवयवः इति चिन्तयति। प्रथमं सः चिन्तयति आं हस्तः इव कञ्चुकमपि अवयवः इति। तदनन्तरं सः शिशुः बहुवारं चिन्तयित्वा आवापं कृत्वा उद्वापं कृत्वा सर्वं चिन्तयित्वा सः एवं वदति, न कञ्चुकं तावत् न अवयवः। किं कारणं? कञ्चुकं कदाचित् एव उपलभ्यते, कदाचित् न उपलभ्यते। मनुष्यः आगच्छति, कदाचित् कञ्चुकेन सह आगच्छति, कदाचित् तावत् उत्तरीयेण साकम् आगच्छति। तर्हि उत्तरीयं कञ्चुकम् इत्येतत् सर्वम् अवयवः नास्ति। वदति यो हि अवयवः सः कदाचित् तत्र उपलभ्यते एव। अयं तु न तथा। पश्य अन्यदपि अस्ति। अहं किम् उक्तवान्, कञ्चुकं कदाचित् उपलभ्यते कदाचित् न उपलभ्यते इति तथा अहम् उक्तवान्। नागेशः वदति अनुबन्धः कदापि न उपलभ्यते इति। व्याकरणशास्त्रे एव ङि ओसु सुप् इति उपदेशकाले अनुबन्धेन सह
प्रत्ययः उपदिश्यते लोकव्यवहारे एकस्मिन्नपि शब्दे पकारः न उपलभ्यते अतः अनुबन्धः न अवयवः अवगम्यते वा कदापि रामेषु इत्यत्र पकारः नास्ति कृष्णेषु नास्ति हरिषु नास्ति गुरुषु नास्ति रमासु इत्यत्र नास्ति नदीषु इत्यत्र नास्ति कुत्रापि मरुत्सु इत्यत्रापि नास्ति यत्र कुत्रापि पकारः नास्ति यदि अवयवः तर्हि कुत्रापि एकत्र उपलभ्यते एव उपलभ्यते इदानीं केशाः सन्ति सः केशाः अस्माकम् अवयवाः एव यदा मुण्डनं कुर्मः तदानीं न उपलभ्यते परन्तु मुण्डनात् पूर्वम् उपलभ्यन्ते किल एवं केचन अवयवाः सन्ति अयं तावत् कदापि कलाशालां प्रति न आगच्छति केचन छात्राः तद् न आगच्छन्ति तद्वत् अयम् अनुबन्धः कदापि न उपलभ्यते तर्हि कथम् अवयवः एवं च कः निर्णयः इत्युक्ते अनुबन्धाः न अवयवाः यो हि अवयवः सः कदाचित् तत्र इत्युक्ते अवयविनी उपलभ्यते एव अयं तु न तथा किं कारणं तदर्थभूते विधेये तदर्थभूतः विधेयः एव तदर्थभूतः अनुबन्धस्य किमर्थम् अनुबन्धः उपदिष्टः इत्युक्ते विधेयार्थम् उपदिष्टः पश्यतु इदानीं व्याकरणं कथमस्ति इत्युक्ते लक्ष्यलक्षणे व्याकरणं पाणिनिः यदा सूत्राणि रचितवान् ततः प्रागेव शब्दप्रयोगाः लोके सन्ति एवञ्च शब्दप्रयोगाः प्रयुक्ताः शब्दाः किल तेषां शब्दानां ज्ञानार्थमेव सूत्राणि लिखति तर्हि प्रथमं शब्दप्रयोगः तदनन्तरमेव शास्त्रम् पश्यतु रामेषु कृष्णेषु हरिषु रमासु वनिक्षु मरुत्सु इति एते प्रयोगाः प्रथममेव सन्ति तत्र पाणिनिः चिन्तयति सर्वत्र सु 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 इति विद्यते किल पाणिनिः स्वयमेव कल्पयति वस्तुतः रमासु कृष्णेषु हरिषु इत्येव वस्तुतः वास्तविकः शब्दः तत्र सु इति विद्यते किल सः तावत् सप्तमी एकवचनप्रत्ययः इति स्वयं कल्पयित्वा सु इति तदर्थं पकारेण सह वस्तुतः प्रयोगे सु एव परन्तु केवलं सु इति विधेयत्वेन न कल्पितवान् सु इत्यनेन सह पकारमपि संयोज्य सुप् इति उपदिष्टवान् तर्हि अनुबन्धः पकारः किमर्थं प्रयुक्तः इत्युक्ते सु इति एतदर्थं प्रयुक्तः अवगम्यते वा इदानीं गुडिका विद्यते औषधं विद्यते फार्मसीतः औषधालयात् औषध आपणात् औषधं स्वीकुर्मः औषधमेव अस्माकं उद्देश्यं विद्यते परन्तु सः आपणिकः औषधेन सह कागजमपि प्रयच्छति कस्मिंश्चित् कागजे औषधं निक्षिप्य तत् केनचित् प्रकारेण बन्धयित्वा सः प्रयच्छति किं कागदम् आवश्यकं न कागदं किमर्थं दत्तम् इत्युक्ते औषधार्थं कागदवत् एते सन्ति के इत्युक्ते अनुबन्धाः प्रधानं किम् इत्युक्ते सु एव तदर्थं पकारः उपदिष्टः अवगतं वा एवं च तदर्थभूते पकारः अनुबन्धः तदर्थभूतः कः इत्युक्ते सु इति तेन सह पकारः कुत्रापि न उपलभ्यते कुत्रापि इत्युक्ते रामेषु न उपलभ्यते रमासु न उपलभ्यते कृष्णेषु न कुत्रापि न उपलभ्यते एवं च पकारः सु इत्यस्य न अवयवः इति अस्माकं निश्चयः इदानीं तदर्थभूते विधेये कदापि अदर्शनात् समाप्तं तर्हि कः निर्णयः अनुबन्धः प्रधानस्य न अवयवः इति निर्णयः जातः इतः परं कश्चन संशयः शित् किदित्यादौ समीपे अवयवत्व आरोपेण समासः बोध्यः
इदानीम् उक्तं सिद्धान्तः एतत् परिभाषायाः अर्थः उक्तः तदनन्तरं कश्चन पृच्छति व्याकरणशास्त्रे षित् कित् इत्येवं व्यवहाराः सन्ति पाणिनिव्यवहाराः तत्र अनेकाल्षित् सर्वस्य इति सूत्रं विद्यते षित् इति सः वदति कित् किति च किं किति च किङिति च इति सः वदति कित् नाम कः अर्थः कित् इत्यस्य कः अर्थः क इत् यस्य सः कित् षित् नाम कः श इत् यस्य सः षित् अवगम्यते वा इदानीम् एकं स्वीकुरु षित् इति स्वीकुरु षित् इति एकं स्वीकुरु षित् नाम किम् इत्युक्ते श इति यस्य सः षित् इति उक्तं षितः उदाहरणं किं नाम औष् एकं स्वीक्रियतां सु औ जस् अम् औट् शस् इति विद्यते अम् औट् शस् अष्टाभ्यः औष् इति किञ्चित् सूत्रं किं सूत्रम् अष्टाभ्यः औष् तत्र अष्टन् इति प्रातिपदिकम् अष्टन् इति प्रातिपदिकं जस् इति विभक्तिप्रत्ययः सु औ जस् तद्वत् शस् इत्यपि विभक्तिप्रत्ययः अष्टन् जस् अष्टन् शस् वदतु अष्टन् जस् अष्टन् शस् इति विद्यते अष्टन् नकारस्य हलन्त्यम् इत्संज्ञा भवति तर्हि अष्ट जस् अष्ट शस् जस् इति विद्यते किल इदानीम् अष्टन अविभक्तौ इति सूत्रेण आकारः आदेशः भवति अष्टनः अविभक्तौ नकारस्य लोपः उक्तः मया किम् अष्टन् इत्येव किल उक्तं भवतु अष्टनः अविभक्तौ इति किञ्चित् सूत्रं तेन किं भवति अष्टन् इत्यत्र नकारस्य आकारः भवति अष्ट आ जस् अष्ट आ शस् इदानीम् अष्ट आयनयो अकसवर्णे दीर्घः अष्टा जस् अष्टा शस् अवगतं वा जस् शस् इति विद्यते किल तयोः उभयोः अपि स्थाने औष् इति एकः आदेशः विधीयते जस् शसु किम् अष्टाभ्यः औष् किं सूत्रम् अष्टाभ्यः औष् इति सूत्रं तेन जस् शस् इति उभयोः स्थाने औष् इति आगच्छति कः आगच्छति औष् अष्टा औष् अष्टा औष् इति तत्र वृद्धिरेति इति वृद्धौ कृतायाम् अष्टौष् अष्टौष् कथम् अष्टौष् अष्टौष् शकारस्य हलन्त्यम् इति सूत्रेण इत्संज्ञा भवति पूर्वमेव इत्संज्ञा भवति तस्य तावत् इदानीं लोपः भवति तेन अष्टौ किं रूपम् उदाहरणार्थम् उक्तं मया तत्र बहूनि ज्ञेयानि सन्ति परन्तु औष् इति विद्यते किल तस्य षित् इति नाम किं नाम षित् औष् षित् किमर्थं तथा नाम इत्युक्ते ष इत् यस्य सः षित् शकारः त्यज्यतां शकारस्य इत्संज्ञा लोपः इदानीम् औ इत्येव विद्यते कः विद्यते औ औ नाम षित् औ नाम षित् कथम् औ षित् इत्युक्ते ष इत् यस्य सः इत्येवं विग्रहः यस्य इत्युक्ते यस्य औ इत्यस्य ष शकारः इत्संज्ञकः अस्ति सः औकारः षित् अवगतं वा यस्य औकारस्य शकारः इत्संज्ञकः अस्ति सः औकारः षित् इदानीम् औ षित् वा न वा षित् इदानीम् अष्टौ इत्यादि प्रयोगाः सम्भवन्ति इदानीं प्रश्नः पुनः वद किमुक्तं त्वया षित् इत्यस्य कथं विग्रहः कृतः ष इत् यस्य सः यस्य इत्युक्ते कस्य यस्य औकारस्य ष शकारः इति उक्तं पृच्छति पुनः वद यस्य ष इति उक्तं किल यस्य इत्युक्ते षष्ठी विभक्तिः भवति यस्य इति षष्ठी विभक्तिप्रत्ययः कदा भवति इत्युक्ते यदा द्वयोः मध्ये अवयविभावरूपः सम्बन्धः अस्ति तदानीमेव षष्ठी पश्यतु मम हस्तः इति वदामि मम इत्युक्ते अस्मत्शब्दवाच्यः अहं
हस्तः अस्मच्छब्दवाच्यः यः अयम् एतस्य हस्तस्य च मध्ये कः सम्बन्धः अवयविभावरूपः सम्बन्धः मम गृहं तन्मास्तु स्वस्वामिभावः मम नेत्रं देवदत्तस्य नेत्रं देवदत्तस्य कर्णः इति वदामः कर्णः अवयवः देवदत्तः अवयवी यज्ञदत्तस्य नासिका यज्ञदत्तः अवयवी नासिका अवयवः तदानीमेव षष्ठी भवति अवगतं वा यदा एकः अवयवः अस्ति अन्यः तावत् अवयवी अस्ति तदानीमेव अवयविवाचकात् षष्ठी भवति एवं लोके अस्ति शास्त्रेपि एवमेव इदानीं त्वया किम् उक्तम् औष् इत्यत्र शकारः इत्संज्ञां प्राप्य लुप्तः गतः परन्तु इदानीं त्वया किम् उच्यते अयम् औकारः षित् कथम् अयम् औकारः षित् इति उच्यते तस्य कथं विग्रहः इत्युक्ते यस्य औकारस्य शकारः इत् इति त्वया विग्रहः उक्तः तत् साधु परन्तु यस्य शकारः यस्य ष इत्युक्ते षष्ठी किमर्थं प्रयुज्यते अवयवार्थे एव किल तर्हि तेन प्रयोगेन षित् एवमेव सर्वत्र षित् कित् ङित् इति एवं सर्वत्र कथनेन किं ज्ञायते इत्युक्ते प्रधानस्य इत्संज्ञकाः अवयवाः एव इति ज्ञायते परन्तु त्वया इदानीं किम् उक्तम् अनुबन्धाः न अवयवाः इति उक्तं तत् कथं सङ्गच्छते किम् अनुबन्धाः अवयविना साकं कदापि न उपलभ्यन्ते इति हेतोः अनुबन्धाः न अवयवाः इति मया स्वीकर्तव्यम् अथवा षित् कित् इत्येवम् आचार्य पाणिनिः व्याकरणे निर्दिशति कथं तत्र विग्रहः ष इत् यस्य इति षष्ठी प्रयोगः षष्ठी कदा भवति इत्युक्ते अवयविभावे सत्येव तेन प्रयोगेन ज्ञायते अनुबन्धाः अवयवाः एव इति एवं स्वीकर्तव्यम् इति संशयः इति पृच्छति तदानीं वदति नागेशः न ष यस्य ष इत् यस्य क इत् यस्य ङ इत् इति षष्ठी प्रयुज्यते किल सः सर्वोऽपि प्रयोगः औपचारिकः सः उपचारि वस्तुतः उभयोर्मध्ये अवयविभावः नास्ति इदानीं कश्चन अध्यापकः अस्ति शिष्यः अस्ति अध्यापकः शिष्यं प्रति वदति अयं मम पुत्रः इति वस्तुतः किं तस्य पुत्रः न पुत्रवत् पुत्रसदृशः इति कारणात् पुत्रः इति वदति एवञ्च मम पुत्रः यद्यपि तयोः पुत्रभावः नास्ति तथापि उपचारेण सः शब्दः षष्ठी प्रयुज्यते किल तद्वत् ष इत् यस्य इत्यत्र औकारस्य शकारस्य च मध्ये अवयविभावः नास्ति तथापि षष्ठी उपचारतः प्रयुज्यते इत्युक्ते प्रकृते शिष्यः अस्ति किल शिष्यं प्रति अध्यापकः मम पुत्रः इति वदति तस्मिन् शिष्ये पुत्रत्वम् आरोपयति அவன் சிஷ்யனை சிஷ்யன்தான் அவன் பையன் இல்லை அவனை பையன் மாதிரி இவனால் மனசில் நினச்சிக்கிறான் एवञ्च पुत्रत्वम् आरोपयति आरोपयित्वा आरोप्य किं वदति सः मम इति षष्ठीं प्रयुङ्क्ते सः अध्यापकः तद्वत् प्रकृते अपि औष् इति विद्यते किल औकारस्य अतीव समीपे शकारः अस्ति औकारस्य अतीव समीपे अस्ति यः समीपे अस्ति सः अवयवः इति आरोप्य अवयवत्वम् आरोप्य एव यद्यपि अवयवः नास्ति तथापि अवयवः इव अस्ति अवयवः यथा अस्माकं समीपे एव अस्ति तद्वत् एषः शकारः अपि औकारस्य समीपे विद्यते इति कारणात् यद्यपि नावयवः तथापि अवयववत् निर्दिश्यते अतः
यस् श यत् यस्य इत्यत्र यद्यपि षकारस्य अवयवत्वं नास्ति तथापि अवयवत्वम् आरोप्य षष्ठी प्रयुज्यते। शित् सर्व कित् इत्यत्रापि कित् क इति यस्य सः कित् इत्य तुगागमः अस्ति तुक् तुक्कागमः कित् तुक् इति विद्यते। ह्रस्वस्य पिति कृति तुक् तत्र कृत्वा तन्मास्तु किं विकृत्य प्रकृत्य तकारः तुक् वस्तुतः ककारः न श्रूयते। तर्हि कथं क इत् यस्य सः इति कथं प्रयुज्यते इत्युक्ते समीपे अवयवत्व आरोपेण शित् कित् इत्यादौ समीपे अवयवत्व आरोपेण समासः बोध्यः। एवं रीत्या निर्वाहः करणीयः इति एकत्र समाधानम् उक्तम्। अन्यत्रापि सः पृच्छति इदानीम् एतेन वाक्येन किं सिद्धम् इत्युक्ते अनुबन्धः यद्यपि प्रधानस्य न अवयवः तथापि व्याकरणशास्त्रे प्रधानेन सहैव विद्यते इति कारणात् अवयवः यथा प्रधानेन सहैव विद्यते तथा प्रायः अयं सहैव विद्यते इति कारणात् अनुबन्धे अवयवत्वम् आरोप्यते। अवयवत्वं यद्यपि नावयवः तथापि अवयवः इव अस्माभिः स्वीक्रियते। अतः तत्र अवयवषष्ठी प्रयुज्यते। आरोपित अवयवत्वम् आदाय षष्ठी प्रयुज्यते इत्येवम् अत्र समाधानम् उक्तं। सः अन्यत्रापि पृच्छति तर्हि द्वौ प्रधानौ स्तः द्वयोः मध्ये एकः अनुबन्धः तर्हि एकः एव अनुबन्धः अलम्। सः मध्ये विद्यमानः एकः अनुबन्धः पूर्वस्यापि अत्यन्तं समीपे विद्यते परस्यापि अत्यन्तं समीपे विद्यते। एवञ्च पूर्वं प्रत्यपि सः अवयवः अस्तु अवयवसदृशः अस्तु परं प्रत्यपि सः अवयवसदृशः अस्तु इत्येवं भवति वा इति तदनन्तरं सः पृच्छति। सावधानेन सम्यक् पठित्वा आगच्छ। श्वः पाठयामि। ओं नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदाय।